ओ भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते चतुर्थ स्कंधे अथ त्रिंशो अध्यायः। बोलो सुखदेव जी महाराज की जय। श्री व्यास जी महाराज की जय। श्री विदुर उवाच ये त्वयाभिहिता ब्रह्मन् सुताः प्राचीन बर्हिषः ते रुद्रगीतेन हरिं सिद्धिमापुः प्रतोष्यकाम्। किं बार्हस्पतेः परत्रवाथ कैवल्यनाथ प्रिय पार्श्ववर्तिनः आसाद्य देवं गिरिशं यदृच्छया प्रापुः परं नूनमथ प्रचेतसः। श्री मैत्रेय उवाच प्रचेतसोऽन्तरुदधो पितुरादेशकारिणः जपयज्ञेन तपसा पुरञ्जनम् अतोषयन् 10 वर्षसहस्रान्ते पुरुषस्तु सनातनः तेषामाविर्भूतकृच्छं शान्तेन शमयन् रुचा सुपर्णस्कन्धमारूढो मेरुशृङ्गमिवाम्बुदः पीतवासा मणिग्रीवः कुर्वन् वितिमिरादिशः काशेष्णुना कनकवर्णविभूषणेन व्राजत्कपोलवदनो विलसत्किरीटः अष्टायुधैरनुचरैर्मुनिभिः सुरेन्द्रैः रासेवितो गरुडकिन्नरगीतकीर्तिः पीनायताष्टभुजमण्डलमध्यलक्ष्म्या स्पर्धच्छ्रेया परिवृतो वनमालयाद्यः बर्हिष्मतः पुरुष आह सुतान् प्रपन्नान् पर्जन्यनादरुतया सघृणावलोकः। श्री भगवान उवाच वरं वृणीध्वं भद्रं वो यूयं मे नृपनन्दनाः सौहार्देना पृथग् धर्मास्तुष्टोऽहं सौहृदेन वः यो नुस्मरति सन्ध्यायां युष्माननुदिनं नरः तस्य भ्रातृस्वात्मसाम्यं तथा भूतेषु सौहृदं ये तु मां रुद्रगीतेन सायं प्रातः समाहिताः स्तुवन्त्यहं कामवरान् दास्ये प्रज्ञां च शोभनां यद्यूयं पितुरादेशं गृहीष्टमुदान्विताः अथवा उशती कीर्तिर्लोकाननुभविष्यति भविता विश्रुतः पुत्रो नवमो ब्रह्मणो गुणैः य एतामात्मवीर्येण त्रिलोकीं पूरयिष्यति कण्डोः प्रम्लोचया लब्धा कन्या कमललोचना तां चापविद्धां जग्रहुर्भूरुहा नृपनन्दनाः क्षुच्छामायामुखे राजा सोमः पीयूषवर्षिणीं देशिनीं रोदमानाया निदधे सा दयान्वितः प्रजाविसर्ग आदेष्टाः पित्रा मामनुवर्तता तत्र कन्याम्बरारोहां तामुद्वहतुमाचिरम् अपृथग्धर्मशीलानां सर्वेषां वः सुमध्यमा अपृथग्धर्मशीलेयं भूयात्पत्न्यर्पिताशया देव्यवर्षसहस्राणां सहस्रमहतौजसः भौमान् भोक्ष्यत भोगान् वै देव्याश्चानुग्रहान् मम अथ मय्यन्पायन्या भक्त्या पक्वगुणाशयाः उपयास्यथ मद्धाम
निर्वेद्य निर्यादतः ग्रहेष्वाविशतां चापि पुंसां कुशलकर्मिणां मदवार्तायातयामानां न बन्धाय ग्रहामताः न्यवध्रदये यज्ञो ब्रह्मैतद्ब्रह्मवादिभिः न मुह्यन्ति न शोचन्ति न हृष्यन्ति यतो गताः। श्री मैत्रेय उवाच। एवं ब्रुवाणं पुरुषार्थभाजनं जनार्दनं प्राञ्जलयः प्रचेतसा तद्दर्शनध्वस्तमोरजोमला गिरा गृणन् गदगदया सुहितमं। श्री प्रचेतस ऊचु। नमो नमः क्लेशविनाशनाय निरूपितोदारगुणाह्ववाय मनोवचो वेगपुरोजवाय सर्वाङ्क्षमार्गैर्गताध्वने नमः। शुद्धाय शान्ताय नमः स्वनिष्ठया मनस्य पार्थं बिलसद्वयाय नमो जगत्स्थानलयोदयेषु गृहीतमाया गुणविग्रहाय नमो विशुद्धसत्त्वाय हरये हरिमेधसे वासुदेवाय कृष्णाय प्रभवे सर्वसात्वतां नमः कमलनाभाय नमः कमलमालिने नमः कमलपादाय नमस्ते कमलेक्षण नमः कमलकिञ्जल्क पिशङ्गामलवाससे सर्वभूतनिवासाय नमो युङ्क्षुमहिषाक्षिणे रूपं भगवता त्वेतद् शेषक्लेशसङ्क्षयम् आविष्कृतं नः क्लिष्टानां किमन्यद् अनुकम्पितम् एतावत् त्वं हि विभुर्भिः भाव्यं दीनेषु वत्सलैः यदनुस्मर्यते काले स्वबुद्ध्या भद्ररन्धन येनोपशान्तिर्भूतानां क्षुल्लकानां पीहताम् अन्तर्हितो अन्तर्हृदये कस्मान्नो वेदनाशिषः असावेशवरोऽस्माकम् ईप्सितो जगतः पते प्रसन्नो भगवान् येषाम् अपवर्गगुरुर्गतिः वरं वृणीमहेथापि नाथ त्वत्परतः परात् नह्यन्तस्त्वद्विभूतीनां सोऽनन्त इति गीयसे परिजातेञ्जसा लब्धे सारङ्गोन्नयन्न सेवते त्वदङ्घ्रिमूलमासाद्य साक्षात् किं वृणीमहे यावत् ते मायया स्पृष्टा भ्रमाम इह कर्मभिः तावद्भवत् प्रसङ्गानां सङ्गः स्यान्नो भवे तुलयां लवे नापि न स्वर्गं न पुनर्भवं भगवत् सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः यत्रेड्यन्ते कथामृष्टास्तृष्णायाः प्रशमो यतः निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन यत्र नारायणः साक्षात् भगवान् यासिनां गतिः संस्तूयते सत्कथासु मुक्तसङ्गैः पुनः पुनः तेषां विचरतां पदभ्यां तीर्थानां पावनेच्छया भीतस्य किं न रोचेत
तावकानां समागमः। वयं तु साक्षात् भगवन् भवस्य प्रियस्य सख्युः क्षणसङ्गमेन सुदुश्चिकित्स्यस्य भवस्य मृत्युर्भिषक्तमं त्वाद्य गतिं गताः स्मः। यन्नः स्वधीतं गुरवः प्रसादिता विप्राश्च वृद्धाश्च सदानुव्रत्या आर्यान्नताः सुहृदो भ्रातरश्च सर्वाणि भूत्यान् अनसूययैव। यन्नः सुतप्तं तप एतदीश निरन्धसां कालमदभ्रमप्सु सर्वं तदेतत् पुरुषस्य भूम्नो व्रणीमहे ते परितोषणाय। मनुः स्वयंभूर्भगवान् भवश्च येने तपोज्ञानविशुद्धसत्त्वाः अदृष्टपारा अपि यन्महिम्नः स्तुवन्त्यथो त्वाम् आत्मसमं गृणीमः। स्तुवन्त्यथो त्वात्मसमं गृणीमः। नमः समाय शुद्धाय पुरुषाय पराय च वासुदेवाय सत्त्वाय तुभ्यं भगवते नमः। श्री मैत्रेय उवाच। इति प्रचेतोभिर्भिष्टुतो हरिः प्रीतस्तथेत्याह शरण्यवत्सलः। अनिच्छतां यानं तृप्तचक्षुषां ययौ स्वधामानपवर्गवीर्यः। अथ निर्याय सलिलात् प्रचेतस उदन्वतः वीक्ष्याकुप्यन्द्रुमैश्छन्नां गां रोदधूमिभोक्षितैः। ततोऽग्निमारुतौ राजन् न मुञ्चन्मुखतो रुषा महीं निर्विरुद्धं कर्तुं संवर्तक इवात्यये। भस्मसात् क्रियमाणास्तान् द्रुमान् वीक्ष्य पितामहः आगतः शमयामास पुत्रान् बर्हिष्मतोन्नयैः। तत्रावशिष्टा ये वृक्षा भीता दुहितरं गतदा उज्जहृष्टे प्रचेतोभ्य उपदिष्टा स्वयंभुवा। ते च ब्रह्मण आदेशान् मारिषामुपयेमिरे यस्यां महद्वज्ञानात् जन्यजनयोनिजः चाक्षुषे त्वन्तरे प्राप्ते प्राक्सर्गे कालविद्रुते। यः ससर्ज प्रजा इष्टाः सदक्षो दैवचोदितः यो जायमानः सर्वेषां तेजस्विना रुचा स्वयोपादत्त दाक्ष्याच्च कर्मणां दक्षमब्रुवन्। तं प्रजा सर्गरक्षायां नादिरभिषिच्य च युयुजे अन्याश्च सा वै सर्वप्रजापतेन। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थ स्कन्धे 300 अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 300 अध्यायः। श्री मैत्रेय उवाच। तत् उत्पन्न विज्ञाना आस्वधोक्षज भाषितं स्मरन्त आत्मजे भार्यां विसृज्य प्राव्रजन् गृहात्। दीक्षिता ब्रह्मसत्रेण सर्वभूतात्ममेधसा प्रतीच्यां दिशि वेलायां सिद्धो भूध्यत्र जाजलिः। तन्निर्जितप्राणमनो वचो दृशो जितासनान् शान्तसमान विग्रहान् परे मले ब्रह्मण्योजितात्मनः। सुरासुरेड्यो ददर्शे स्म नारदः तमागतं त उत्थाय प्रणिपत्यभिनन्द्य च पूजयेत्
कृत्वा यथा देशं सुखासीनमथा ब्रुवन्। श्री प्रचितश ऊचु स्वागतं ते सुरर्षेद्य दिष्टया नो दर्शनं गतः तौ चङ्क्रमणं ब्रह्मन् अभयाय यथा रवे। तौ चङ्क्रमणं ब्रह्मन् नभयाय यथा रवेः। यदादिष्टं भगवता शिवेनाधोक्षजेन च तद्ग्रहेषु प्रसक्तानां प्रायशः क्षपितं प्रभो तन्नः प्रद्योतयाध्यात्म ज्ञानं तत्त्वार्थदर्शनं येनाञ्जसा तरेष्यामो दुस्तरं भवसागरं। श्री मैत्रेय उवाच इति प्रचेत सांप्रष्टो भगवान् नारदो मुनिः भगवत्युत्तम श्लोक आविष्टात्म आब्रवीन् नृपान्। नारद उवाच तज्जन्मतानि कर्माणि तदायुस्तन्मनोवचः नृणाम् एनेह विश्वात्मा सेव्यते हरिरीश्वरः। किं जन्मभिस्त्रिभिर्वेह सौक्लसावेत्रयाज्ञकैः कर्मभिर्वा त्रयी प्रोक्तैः पुंसो अपि विबुधायुषा श्रुतेन तपसा वाक्यं वचोभिश्चित्तवृत्तिभिः बुद्ध्या वाक्यं निपुणया बलेनेन्द्रियराधसा किं वा योगेन सांख्येन न्यासस्वाध्याययोरपि किं वा श्रेयोभिरन्यैश्च न यत्रात्मप्रदो हरिः श्रेयसामपि सर्वेषाम् आत्मा ह्यवधिरर्थतः सर्वेषामपि भूतानां हरिरात्मा आत्मदः प्रियः। यथा तरोर्मूलनिषेचनेन तृप्यन्ति तस्कन्धभुजोपशाखाः प्राणोपहाराच्च यथेन्द्रियाणां तथैव सर्वाहरणमच्युतेज्य यथैव सूर्यात् प्रभवन्ति वाराः पुनश्च तस्मिन् प्रविशन्ति काले भूतानि भूमौ स्थिरजङ्गमानि तथा हरावेव गुणप्रवाह। एतत् पदं तज्जगदात्मनः परं सकृद्विभातं सवितुर्यथा प्रभा यथा सबो जागृति सुप्तशक्तयो द्रव्यक्रियाज्ञानभेदा भ्रमात्ययः यथा नभस्य भ्रतमः प्रकाशा भवन्ति भूपा न भवन्त्यनुक्रमात् एवं परे ब्रह्मणि शक्तयस्त्वं रजस्तमः सत्त्वमिति प्रभाः। तेनैकमात्मानं शेषदेहिनां कालं प्रधानं पुरुषं परेशं स्वतेजसा ध्वस्तगुणप्रवाहम् आत्मैकभावेन भजध्वमद्धा दयया सर्वभूतेषु सन्तुष्टया केन वा सर्वेन्द्रियोपशान्त्या च तुष्यत्यासु जनार्दनः। अपहत सकलैषणाम्लात्मन् न्यविरतमेधितभावनोपहूतः निजजनवशगत्वमात्मनो अयं न सरति छिद्रवदक्षरः सतां हि न भजति कुमनीषिणां सायुज्यं हरिरधनात्मधनप्रियो रसज्ञः श्रुतधनकुलकर्मणां मदर्ये विदधाति पापं किञ्चनेषु सत्सु श्रियम् अनुचरति तदर्थिनश्च द्विपदपतीन् विबुधाश्च यत्स्वपूर्णः न भजति निजभृत्यवर्गतन्त्रः
कथं मुमुद्विसृजेत् पुमान् कृतज्ञः। श्रीमैत्रेय उवाच इति प्रचेतसो राजन्यायश्च भगवत्कथाः श्रावयित्वा ब्रह्मलोकं ययौ स्वायम्भुवो मुनिः। तेऽपि तन्मुखनिर्यातं यशो लोकमलापहं हरिर्निशम्य तत्पादं ध्यायन्तस्तद्गतिं ययुः। एतत्ते विहितं यन्मां त्वं परिपृष्टवान् प्रचेतसां नारदस्य संवादं हरिकीर्तनं। श्री शुक उवाच य एष उत्तानपदो मानवस्यानुवर्णितः वंशः प्रियव्रतस्यापि निबोधनपसत्तम। यो नारदादात्मविद्याम् अधिगम्य पुनर्महीं भुक्त्वा विभज्य पुत्रेभ्यः ऐश्वरं समगात्पदम्। इमां तु कौसारवीणोपवर्णितां ठत्ता निशम्या जितवादसत्कथां प्रवृद्ध भावोऽश्रुकलाकुलो मुने दर्धारमूर्ध्ना चरणं हृदा हरे। श्री विदुरुवाच सोऽयमद्य महायोगिन् भवता करुणात्मना दर्शितस्तमसः पारो यद्रा किञ्चिन् गो हरिः। श्री शुक उवाच इत्यानम्यतमामन्त्रे विदुरो गजसाह्वयं स्वानां दिद्रक्षुः प्रययौ ज्ञातीनां निर्वृताश्रयः। एतद्यः शृणुयाद् राजन् राज्ञां हरिर्पितात्मनाम् आयुर्धनं यशः स्वस्ति गतिमैश्वर्यमाप्नुयात्। इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्रयां पारमहंस्यां संहितायां चतुर्थ स्कन्धे प्रचेत उपाख्यानं नाम 31 बोलो वृंदावन बिहारी लाल की जय। इति चतुर्थः स्कन्धः सम्पूर्णं। हरि ओं तत्सत्। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।